ॐ यो ब्रह्मा ब्रह्मणवज्जहार प्राणेशिरकृत्तिवासा पिनाकी ईशानो देवः सनायुर्दधातु तस्मै जुहोमि हविषा घृतेन बिभ्राजमानः शरीरस्य मज्जाद्रोचमानो घर्मरुचिर्य आगात् समृत्युपाशानपनद्य घोरानिहायुषेण कृतमत्तु देवः ब्रह्मज्योतिर्ब्रह्मपत्रेषु गर्भय्यमाददात्पुरुरोपम् जयन्तम् सुवर्णरम्भग्रहमर्कमर्चन्तमायुषे वर्धयामो घृतेन श्रियम् लक्ष्मीमौबलाम्बिकाङ्गाम् षष्ठीम् च यामिन्द्रसेनेत्युदाहुः ताम् विद्याम् ब्रह्मयोनिकम् स्वरूपामिहायुषे तर्पयाम घृतेन दाक्षायण्यः सर्वयोन्य।